श्रीगुरुभ्यो नमः। मम नाम यशस्विनी। अहं दशमी कक्षायाः छात्रा अस्मि। अस्मिन् हर्षप्रदे अवसरे अहं शिक्षकदिनम् अधिकृत्य किञ्चित् वक्तुमागता अस्मि। सितम्बर् मासस्य 5 दिनाङ्के आभारतं शिक्षकदिनम् आचर्यते। इदं दिनं सर्वपल्ली राधाकृष्णमहोदयस्य जन्मदिनं। सः कश्चित् उत्तमः शिक्षकः आसीत्। सः शिक्षणक्षेत्रम् अतीव प्रीणाति स्म। तस्य सम्माने तस्य जन्मदिनाङ्के शिक्षकदिनम् आचर्यते। शिक्षणमेव मानवतां बोधयति। शिक्षणेन विना मानवजीवनं पशुवदिव भवति। अतः अस्मिन् पुण्यदिने अहं मम शिक्षकेभ्यः सर्वेभ्यः मम साष्टाङ्गान् प्रणामान् समर्पयामि। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः।